अभिवादे अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। वैश्विक खाद्य सुरक्षा क्षेत्रे भारतीयं योगदानमस्ति विशिष्टं। दिल्ल्यां वर्ल्ड फूड इंडिया इत्याख्यायाः प्रदर्शन्याः उद्घाटनावधौ प्रधानमन्त्रिणा विहितं सम्बोधनं। भारते अस्ति वैविध्यापेक्षा मापनपरं शक्तित्रयम्। सामान्य कृषकाः विपणि क्षेत्रस्य शक्तित्वेन प्रतिष्ठामाप्यमानाः। प्रधानमन्त्री मोदी ग्रेटर नोएडा इत्यत्र अन्ताराष्ट्रिय वाणिज्य प्रदर्शन्याः कृतवान् उद्घाटनं। सहैव राजस्थान राज्ये सपादैकलक्षकोट्यधिकरूप्यकाणां विकासपरियोजनाः उपाहृतवान् असौ। प्रधानमन्त्रिणा उक्तं भारते एव भविष्यति सूक्ष्मतन्त्रतः बृहत्तन्त्राणां निर्माणम्। विदेशमन्त्री डॉक्टर एस जयशंकरः न्यूयॉर्क इत्यत्र 20 देशवर्तिनां विदेशमन्त्रिणाम् उपवेशनं समबोधयत्। असौ उक्तवान् समाधानं वार्तया अथ कूटनीत्या वा भवेत्। विकासं संकटापन्नं संस्थाप्य शान्तिः कथमपि नास्ति सुगमा। लेह इत्यत्र स्थितिः सामान्या जायमाना। उपराज्यपालः कवीन्द्र गुप्ता इत्यसौ कथितवान् हिंसा प्रकरणे गहनम् अन्वीक्षणं जायमानम्। अथ हिंसाचारस्य कारकभूतानां बहिर्भागीयानां तत्त्वानां भूमिका अपि नैव निराकर्तुं शक्या। केन्द्रीय गृहमन्त्रालयेन तावत् सोनम वांगचुक इत्यस्य संघटनस्य FCRA इत्येतस्य हि पञ्जीयनं कृतं निरस्तम्। दिल्ल्याम् अभवत् वर्ल्ड पैरा एथलेटिक्स चैंपियनशिप इत्याख्यायाः वैश्विक प्रतियोगितायाः उद्घाटनम्। एतावता भारतेन आयोजितासु बृहत्तमा पैरा एथलेटिक वर्गगता प्रतियोगिता एषा। शताधिकानां देशानां क्रीडकाः सन्ति अत्र सहभागिनः। साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी ह्यः दिल्लीस्थिते भारतमण्डपे ऐषमः वर्ल्ड फूड इंडिया इत्येतं कार्यक्रमं समारब्धवान्। तावत् कार्यक्रमावधौ प्रधानमन्त्री स्वकीये सम्बोधने निरूपितवान् यत् वैश्विक खाद्य सुरक्षार्थं भारतं निरन्तरं योगं प्रददाति इति। प्रधानमन्त्री अग्रे कथितवान् यत् भारतस्य समीपे विविधतायाः मापनशक्तेः च त्रिस्तरीया शक्तिः अस्ति या हि देशस्य अर्थव्यवस्थाम् इतोपि सुदृढां करोति इति। प्रधानमन्त्री मोदी राजस्थान राज्यस्य बांसवाड़ा जनपदे 1,19,सहस्राधिकैकलक्षकोटिरूप्यकसमन्वितानाम् अनेकविकासपरियोजनानां शिलान्यासम् अथ उद्घाटनं च सम्पादितवान्। अत्र क्रमे प्रधानमन्त्री भूयोपि 2,40,सहस्रकोटिरूप्यकमूल्यसंवलितानां माही बांसवाड़ा राजस्थान परमाणु ऊर्जा परियोजनायाः आधारशिलां स्थापितवान्। एतेन साकमेव राजस्थान राज्ये प्रायशः 10,219,सहस्रकोटिरूप्यकसंवलितानां हरितोर्जा परियोजनानाम् उद्घाटनम् अथ शिलान्यासं च सम्पादितवान्। अवधातव्यमस्ति यत् प्रधानमन्त्री राजस्थान महाराष्ट्र मध्यप्रदेश कर्णाटक राज्येषु प्रधानमन्त्री कुसुम योजनायाः अन्तर्गतं 16,500,कोटिरूप्यकाणां व्ययेन निर्मितायाः 3,500तः अपि अधिक मेगावाट् मितायाः सौरीकरण परियोजनायाः उद्घाटनमपि विहितवान्। एतेन सममेव असौ सौरोर्जा नवीकरणीयोर्जा विद्युत् संचरण जलसंसाधन स्वच्छ पेयजलसम्बद्धाः परियोजनाः अपि समारब्धवान्। तत्रैव प्रधानमन्त्री रेल संपर्क सौविध्यं प्रवर्धयितुं वन्दे भारत इति रेलयानद्वयं समेत्य 3 रेलयानेभ्यः हरितध्वजं प्रदर्शितवान्। एतेषु रेलयानेषु बीकानेर दिल्ली कैंट इत्येतयोः क्षेत्रयोः मध्ये वन्दे भारत एक्सप्रेस इत्याख्य रेलयानम् अथ जोधपुर दिल्ली कैंट इत्येतयोः क्षेत्रयोः मध्ये अपि वन्दे भारत एक्सप्रेस इत्याख्य रेलयानम् अथ उदयपुर सिटी चण्डीगढ़ एक्सप्रेस इत्येतद् रेलयानं च सम्मिलितानि सन्ति। मेक इन इंडिया वोकल फॉर लोकल आत्मनिर्भर भारत इत्येतेषाम् अन्तर्गतं स्वप्रतिबद्धतां सततं प्रदर्शयन् प्रधानमन्त्री नरेन्द्र मोदी ह्यः ग्रेटर नोएडा इत्यत्र ऐषमः उत्तरप्रदेशान्ताराष्ट्रिय वाणिज्य प्रदर्शन्याः उद्घाटनं विहितवान्। 5 दिवसीयं हि प्रदर्शनी परम् आयोजनमेतत् सेप्टेम्बर मासस्य 29 दिनाङ्कं यावत् अनुष्ठितं भविष्यति। एतेन उत्तरप्रदेशस्य उत्पादक्षमता नवाचारानुसन्धानसम्बद्धेभ्यः विकासोपक्रमेभ्यः वैश्विकमञ्चः आप्तः भवेत्। वस्तुतः आयोजनोद्देश्यम् अत्रैव निहितमस्ति इति अवधेयास्पदम्।
प्रधानमंत्री नरेंद्र मोदी देशवासिनः सम्प्रार्थितवान् यत् सर्वैः पर्वोत्साहक्रमे स्वदेशनिर्मितानि वस्तूनि एव स्वीकरणीयानि। सहैव असौ परिवर्तमाने सांसारिके परिदृश्ये आत्मनिर्भरतायाः आवश्यकताम् अपि दृढतया निरूपितवान्। प्रधानमन्त्रिणः अनुसारेण साम्प्रतं भारतम् अन्येषु राष्ट्रेषु नैर्भर्यं कथमपि न ईहते इति। दूसरों पर निर्भर होने से ज्यादा व्यवस्था कोई और हो ही नहीं सकती। बदलती हुई दुनिया में जो देश जितना ज्यादा दूसरों पर निर्भर रहेगा, उसकी ग्रोथ उतनी ही कॉम्प्रोमाइज रहने वाली है। और इसलिए भारत जैसे देश को किसी पर निर्भर रहना अब मंजूर नहीं है। इसलिए भारत को आत्मनिर्भर बनाना ही होगा। हर वो प्रोडक्ट जो हम भारत में बना सकते हैं, वो हमें भारत में ही बनाना है। प्रवर्तमाने नवरात्र पर्वकाले बिहार राज्यस्य महिलाः अद्य उपायनं प्राप्नुयुः। अत्र 75 लक्ष महिलानां लेखासु प्रत्येकं लेखायां 10,000 रूप्यकाणि प्रेषितानि भवेयुः। आहत्य 7,500 कोटि रूप्यकाणां हस्तान्तरणम् अद्य भवेत्। वस्तुतः प्रधानमन्त्री नरेंद्र मोदी अद्य बिहार राज्यस्य मुख्यमंत्री महिला वृत्ति योजनायाः समारम्भं कुर्यात्। अनेन हि आर्थिक स्वतन्त्रता वर्धेत अतः सामाजिक शक्तीकरणमपि अभिवृद्धं भवेत्। सहायता राशेः एतस्य उपयोगं लाभार्थिन्यः स्वरुच्यनुसारं कर्तुं प्रभवेयुः। सामान्यतः कृषि पशुपालन हस्तशिल्प वयनादयः उद्यमाः अत्र अन्तर्भूताः सन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुवर्या उत्तरप्रदेशस्य एकदिवसीय यात्रावधौ ह्यः वृन्दावनं सम्प्राप्तवती। असौ दिल्लीतः विशिष्ट रेलयानमाध्यमेन वृन्दावनधाम सम्प्राप्तवती। तत्र राष्ट्रपतिवर्यायाः रेलस्थानके भव्यं स्वागतं जातम्। एतदनु राष्ट्रपतिः श्रीबांके बिहारी इत्याख्ये मन्दिरे सदर्शनं पूजनं विहितवती। श्रीबांके बिहारी इत्याख्ये मन्दिरे पूजनं सम्पाद्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या निधिवनम् अपि गतवती। एतद्धि पवित्रस्थलं वृन्दावनस्य प्राचीनं सिद्धस्थलमस्ति। तावत् तत्र अपि द्रौपदी मुर्मुवर्या श्री स्वामी हरिदासजी महाराजस्य साधनास्थल्याः सश्रद्धं दर्शनं विहितवती। विदेशमन्त्री डॉक्टर एस जयशंकरः न्यूयॉर्क इत्यत्र 20 देशवर्तिनां विदेशमन्त्रिणाम् उपवेशने सहभागितां विहितवान्। स्वके संबोधने तत्र असौ उक्तवान् यत् यूक्रेन गाजा इत्यनयोः संघर्षकारणेन ग्लोबल साउथ इत्येतत् वस्तुतः वर्तिनः ये देशाः सन्ति ते दुष्प्रभाविताः अभवन्। तावदसौ अग्रे उक्तवान् यत् ऊर्जा खाद्योर्वरक सुरक्षा सदृशानां समस्यानां समाधानं वार्तया अथ कूटनीत्या एव जायेत इति। लेह इत्यत्र स्थितिः सामान्या साम्प्रतं जायमाना अस्ति। उपराज्यपालः तत्रत्यः कवीन्द्र गुप्ता इत्यसौ एतस्मिन् सन्दर्भे स्ववक्तव्यं प्रकाशितवान्। असौ कथितवान् यत् हिंसा प्रकरणे तत्र गहनम् अन्वीक्षणं जायमानमस्ति। वस्तुतः हिंसाचारस्य कारकभूतानां बहिर्भागीयानां तत्त्वानां भूमिका एतस्मिन् प्रकरणे कथमपि निराकर्तुं न शक्या इत्यपि तस्य प्रतिपाद्यम्। तावत् केन्द्रीय गृहमन्त्रालयेन सोनम वांगचुक इत्यस्य संघटनस्य FCRA इत्येतस्य हि पञ्जीयनं निरस्तमस्ति। विभिन्न राज्येषु समाचर्यमाणं विधानसभा निर्वाचनम् अभिलक्ष्य सर्वाणि राजनीतिकदलानि तीव्रगत्या कार्यं समाचरन्ति। अत्र अवधौ भारतीय जनता पार्टी इति दलेन बिहार, तमिलनाडु, पश्चिमबंगाल राज्येभ्यः निर्वाचनप्रभाराधिकारिणः नियुक्ताः। तावत् आगामिने बिहार विधानसभा निर्वाचनाय भाजपेति दलं केन्द्रीयमन्त्रिणं धर्मेन्द्र प्रधानं निर्वाचनप्रभाराधिकारित्वेन नियुक्तवत्। तत्रैव केन्द्रीयमन्त्री CR पाटिल इत्यसौ अथ उत्तरप्रदेशस्य उपमुख्यमन्त्री केशवप्रसाद मौर्यः विधानसभा निर्वाचनाय सह प्रभारित्वेन कार्यं करिष्यतः। अपरत्र तमिलनाडुराज्यगतं निर्वाचनम् आलक्ष्य भाजपा इति दलं वरिष्ठनेतारं वैजयन्त पाण्डा इत्येतं तत्रत्य प्रभाराधिकारित्वेन नियुक्तवत्। एतेन सहैव भाजपेति दलेन पश्चिमबंगालराज्याय अपि निर्वाचनप्रभाराधिकारिणः अथ सह प्रभाराधिकारिणः घोषणा कृता।
पश्चिमबङ्गालराज्यस्य विधानसभानिर्वाचनार्थं केन्द्रीयमन्त्री भूपेन्द्र यादवः निर्वाचनप्रभाराधिकारी जातः। अथ त्रिपुराराज्यस्य पूर्वमुख्यमन्त्री बिप्लवदेवः पश्चिमबङ्गालराज्यस्य निर्वाचनाय सह प्रभाराधिकारित्वेन नियुक्तः जातः अस्ति। उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः नवयुगानुरूपं वस्तुसेवाकर परिष्करणम् इत्येतस्मिन् विषये पुनरपि प्रतिपादितवान् यत् वस्तुसेवाकरे नवनियमानां प्रवर्तनेन देशः उत्साहितः अस्ति। सामान्यनागरिकाः, उद्यमिनः, वाणिज्यिकाः अथ अन्येऽपि हितधारकाः प्रधानमन्त्रिणः नरेन्द्रमोदिनः निर्णयं प्रशंसन्ति। योगी आदित्यनाथः इतोपि कथितवान् यत् वस्तुसेवाकरे न्यूनताकारणात् आपणे अपि स्थितिः सुदृढा अस्ति। युवानः आजीविकावसरान् अपि प्राप्नुवन्तः सन्ति इति। बाजार में मजबूती आने, माल की खपत होने के लिए प्रोडक्शन भी बढ़ाना पड़ा है, तो व्यापारी को भी लाभ है, उद्यमी को भी लाभ है और युवाओं के लिए नए रोजगार का सृजन भी हुआ है। विद्यार्थी को नोटबुक, पेंसिल और शिक्षण सामग्री में जीएसटी को 0 किया गया है। नवदिल्ल्यां वर्ल्ड पैरा एथलेटिक्स चैंपियनशिप इत्याख्यायाः प्रतियोगितायाः उद्घाटनं ह्यः जातम्। एतावता भारतेन तावत् आयोजितेषु बृहत्तमं पैरा एथलेटिक् वर्गगतम् आयोजनमेतत् अस्ति, यत्र शताधिकानां देशानां क्रीडकाः सहभागित्वेन उपस्थिताः सन्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।